神よ、すべての人に良い知性と健康を与えてください。すべての人に幸福と喜びと繁栄を与えてください。すべての人に善を行い、すべての人に利益をもたらし、すべての人を守ってください。そして、あなたの甘美な御名が人々の口の中に永遠に残りますように。マントラを108回唱えましょう。ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्। ॐ नीलाञ्जनसमाभासं
रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं
छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं
छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं
छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम् ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तं शम्भुतं तं नमामि शनैश्चरम्スキャナーをスキャンし、ご希望に応じてお支払いください。